इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका ऋचा झा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य बेंगलुरु नगरे मेक इन इंडिया भारते निर्मितम् इत्यमुं पदक्षेपं वर्धयितुं स्वदेशे विनिर्मितेन तेजस विमानेन स्वीयोड्डयनं सम्पूरितवान्। राजस्थाने विधानसभा निर्वाचनाय मतदानं सम्पन्नं। सायं 5:15 यावत् 2,4.68% मतदातारः स्वमताधिकारस्य प्रयोगं कृतवन्तः। गृहमन्त्री अमित शाहः अवोचत् यत् भारतीय जनता पार्टी इति दलस्य तेलंगानायां शासनारूढे सति राज्ये प्रदीयमानस्य धर्माधारितारक्षणस्य उन्मूलनं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः पूर्वाह्ने 11:00 स्वीय मन की बात इति कार्यक्रमस्य 7,100तमस्य संस्करणस्य अन्तर्गतं देशवासिभिः साकं विचारविनिमयं करिष्यति। अपि च गोवायां प्रचल्यमाणे 54तमे भारतस्य अन्ताराष्ट्रिय चलच्चित्र महोत्सवे अस्य वर्षस्य प्रतिष्ठिताय ICFT यूनेस्को पुरस्काराय 10 चलच्चित्राणि प्रतिस्पर्धायां सन्ति। अथ वार्ताः विस्तरेण। कर्नाटक राज्ये मेक इन इंडिया भारते निर्मितम् इत्यमुं पदक्षेपं वर्धयितुं प्रधानमन्त्री नरेन्द्र मोदी अद्य बेंगलुरु नगरे स्वदेशे विनिर्मितेन तेजस विमानेन स्वीयोड्डयनं सम्पूरितवान्। उड्डयनमिदं प्रधानमन्त्रिणः हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्यस्य भ्रमणावधौ जातम्। प्रधानमन्त्री स्वकीये अन्तर्जाल सन्देश पटले लिखितवान् यत् विमानयात्रेयं सुखदा आसीत्। अनेन देशस्य स्वदेशीय क्षमतासु विश्वासः अपि संवर्धितः। राजस्थाने विधानसभा निर्वाचनाय मतदानं सम्पन्नम्। अस्माकं वार्ताहरेण संसूचितं यत् अशेषे अपि राज्ये मतदानाय जनेषु उत्सुकता दरीदृष्टा। सायं 5:15 यावत् 2,4.68% मतदातारः स्वमताधिकारस्य प्रयोगं कृतवन्तः। राज्यपालः कलराज मिश्रः, भाजपा नेता पूर्व मुख्यमन्त्री च वसुन्धरा राजे, अर्जुन राम मेघवालः, CP जोशी, सुभाष बहेरिया, राज्यवर्धन राठौरः, सतीश पूनिया च मतदानं प्रदत्तवन्तः। सहैव मुख्यमन्त्री अशोक गहलोतः, सचिन पायलट, प्रताप सिंह खाचरियावासः, सुभाष गर्गः, रामलाल जाटः, नैके कांग्रेस नेतारः च मतदानं प्रदत्तवन्तः। RLP प्रमुखः हनुमान बेनीवालः स्वपैतृक ग्रामे मतदानं प्रदत्तवान्। गृहमन्त्री अमित शाहः अवोचत् यत् भारतीय जनता पार्टी इति दलस्य तेलंगानायां शासनारूढे सति राज्ये प्रदीयमानस्य धर्माधारितारक्षणस्य उन्मूलनं भविष्यति। असौ राज्यस्यास्य जनैः आग्रहं कृतवान् यत् तैः देशस्य विकासाय भविष्याय च स्वीय प्रतिनिधीनां चयनं करणीयम्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः पूर्वाह्णे 11:00 स्वीये मन की बात इति कार्यक्रमे देशवासिभिः साकं विचारविनिमयं करिष्यति। मन की बात इति अस्य मासिक कार्यक्रमस्य इदं 7,100तमं संस्करणं भविता। अस्य कार्यक्रमस्य प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च सर्वाभिः वाहिनीभिः प्रसारयिष्यते। अयं कार्यक्रमः आकाशवाणी, दूरदर्शनं, प्रधानमन्त्री कार्यालयः, सूचना प्रसारण मन्त्रालयः इत्येतेषां यूट्यूब वाहिनीष्वपि द्रष्टुं शक्यते इति। प्रधानमन्त्रिणः सम्बोधनानन्तरम् अनुक्षणम् अयं कार्यक्रमः क्षेत्रीय भाषाष्वपि श्रोतुं शक्यते। क्षेत्रीय भाषासु अस्य पुनः प्रसारणं रात्रौ भविता।
प्रधानमंत्री नरेंद्र मोदी अद्य मध्याह्ने तेलंगानायाः कामारेड्डी स्थले एकां जनसभां सम्बोधितवान्। तेनोक्तं यत् एतस्मिन् राज्ये यदि भाजपेति दलस्य प्रशासनं नेतृत्वं च आगमिष्यति तर्हि सर्वाणि प्रदत्तानि वचनानि सम्पूरयिष्यन्ते। अत्रावसरे प्रधानमन्त्रिणा तेलंगानायां हरिद्रा विभागस्य जनजातीय विश्वविद्यालयस्य च स्थापना, महिला रक्षण विधेयकं, वन रैंक वन पेंशन इति राममन्दिरं च समेत्य अनेके विषयाः समुत्थापिताः। कथितं च यत् एतादृशानि वचनानि अस्माभिः एव सम्पूरितानि। तेन अग्रे कथितं यत् भाजपेति दलम् अनुसूचित जातीनां कृते निर्धनानां च कल्याणाय कार्यं निष्पादयति। अपि च कृषकाणां कल्याणम् अस्य दलस्य प्राथमिकता वर्तते। अस्य दलस्य प्राथमिकता वर्तते यतोहि कृषक सम्मान निधि योजनान्तर्गतं 75,000,2 लक्षं रूप्यकाणि कृषकाणां वित्तकोशे सम्प्रेषितानि सन्ति। उपराष्ट्रपतिः जगदीप धनखड़ः यूनां शारीरिक स्वास्थ्याय मानसिक स्वास्थ्याय च पोषणस्य आवश्यकता अस्ति। तेन प्रतिपादितं यत् यदा युवानः प्रेरिताः ऊर्जापूरिताः भविष्यन्ति तदा ते उत्कृष्ट प्रदर्शनं करिष्यन्ति। उपराष्ट्रपतिना अद्य संसद भवने G20 थिंक इत्येतस्य प्रश्नमञ्च प्रतिस्पर्धायाः प्रतिभागिनां स्वागतं कृतम्। सहैव नवीन संसद भवनस्य निर्माण विषये अपि सूचना प्रदत्ता। उत्तराखण्डस्य उत्तरकाश्यां सिल्क्यारा सुरंगायाम् अवरुद्धान् 41 श्रमिकान् बहिः निष्कासयितुम् अनेकानि साहाय्योद्धारकार्याणि प्रचलन्ति। तान् श्रमिकान् सुरक्षितुं निष्कासयितुं साहाय्यपट्टिकायाः विस्तारण प्रक्रियायाम् आगतस्य दोषस्य कारणेन सम्प्रति विलम्बो जातः। एतदर्थं साहाय्यदलैः ऊर्ध्वाधर छेदन प्रक्रियां कर्तुं निर्णयः निर्णीतः। एतस्मात् कारणात् सर्वाः व्यवस्थाः अपि क्रियन्ते। मुख्यमंत्री पुष्कर सिंह धामी सातत्येन प्रचलितानाम् आपदुद्धार कार्याणां निरीक्षणं करोति। तेन अधिकारिणः निर्दिष्टाः यत् एतत् अभियानं शीघ्रतया सम्पूर्णीयम्। हरियाणायाः मुख्यमंत्री मनोहर लालः उक्तवान् यत् विकसित भारत यात्रा जनसंवादस्य अन्तर्गतं हरियाणायां 50 दिनानि यावत् एका विकसित भारत संकल्प यात्रा प्रचलिष्यति। यात्रा नगर निगमेषु, प्रखण्ड स्तरे, नगर परिषत्सु 4-5 स्थानेषु अपि च नगरपालिकासु एकस्मिन्नेव काले आयोजयिष्यते। अस्याः यात्रायाः प्राथमिकोद्देश्यं सामान्य जनेभ्यः प्राशासनिक नीतीनां प्रसारणमस्ति। उपायुक्तः अतिरिक्तोपायुक्तश्च अस्यै यात्रायै प्रधानाधिकारी रूपेण कार्यं करिष्यतः। केन्द्रीय शिक्षा कौशल विकास मंत्री धर्मेन्द्र प्रधानः ह्यः ओडिसायाः जटनी नगरे राष्ट्रिय कौशल प्रशिक्षण संस्थानस्य आधारशिलां स्थापितवान्। अस्मिन् अवसरे तेनोक्तं यत् युवकेभ्यः क्षमतावर्धने साहाय्याय संस्थान क्षेत्रीय स्तरे अभ्यर्थन संचालनोच्च गुणवत्तायुतं कौशल प्रशिक्षणं व्यावसायिक शिक्षां च प्रदास्यते। एकः अधिकारी उक्तवान् यत् राष्ट्रिय कौशल प्रशिक्षण संस्थानं न केवलं राष्ट्रियोद्यमिता लघु व्यवसाय संस्थानं, राष्ट्रिय कौशल विकास निगमम् अपि च कौशल भारतान्ताराष्ट्रिय केन्द्रं सदृशानि संस्थानानि समायोजयति, अपि तु विविध कौशल विकास क्रियाकलापेभ्यः एकस्य संभावित केन्द्रस्य रूपेण अपि पल्लवितं भविष्यति। राष्ट्रिय आपद प्रबंधन संस्थानेन आपद संकट न्यूनीकरणे रणनीतिक सहभागित्वं विनिर्मातुं ऊर्जा संसाधन संस्थानेन सह एकस्मिन् सन्धिपत्रे हस्ताक्षरं कृतम्। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलितस्य संस्कृत साप्ताहिकी इति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः पुनः रविवासरे 20 निमेषाधिकैकवादनतः भविष्यति इति वार्ताः।